श्रीहयग्रीवसहस्रनामस्तोत्रम् श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याजेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। श्रीकाश्यप उवाच तातमे श्रीहयग्रीवनाम्नां साहस्रमुत्तमम् अध्येतुं जायते काङ्क्षा तत्प्रसीदमयि प्रभो इति पृष्टस्तदोवाच ब्रह्मा लोकपितामहः श्रेयसामपि च श्रेयः काश्यपेह विशाम्पते अमत्या विहितं पापं मूलतो हि विनश्यति रहस्यानां रहस्यं च पावनानां च पावनम् प्रायश्चित्ते कृते तस्य कर्ताण निरयी भवेत् कामतस्तु कृते पापे प्रायश्चित्तशतेन च तन्न नश्यति तत्कर्ता व्यवहारस्य जायते एवं दुरपनोदानां बुद्धिपूर्वमहांहसाम् आवर्जनकराणामप्यन्ते निष्कृतिरीरिता प्रणम्यमाणसतया मन्त्ररत्नानुकीर्तनम् हंसनामसहस्रस्य पठनं शिरसान्वहम् प्रणम्य भगवद्भक्तपादोदकनिषेवणम् तदेतत्त्रितयं सर्वपापसङ्घातनाशनम् इतीदं परमं गुह्यं हंसो हयशिरोहरिः वेदोपदेशसमये मां निबोध्योपतिष्ठवान् अनेन मन्त्ररत्नेन महाश्व शिरसोहरेः सहस्रनामभिस्तुल्या निष्कृतिर्नेतरां हसाम् अनन्यभगवद्भक्तपादोदकनिषेवणम् एतद्वयोपदेशाङ्गमादौ स्वीकार्यमिष्यते इत्युक्त्वानन्तगरुडविश्वक्सेनपदोदकम् आदौ मां प्राशयन् अन्ते परिशुष्ये कृतां हसे आत्मनो नाम साहस्रं सर्षिच्छन्दोधिदैवतम् संन्यासमुद्रिकाभेदं मह्यं साङ्गमुपादिशत् यथावत्तदितं वत्स दद्यां ते शृणु तत्त्वतः यत्प्राप्यात्यन्तिका वृत्तिनिवृत्त्या मोक्षमेष्यति हयास्य नाम साहस्रस्तोत्रराजस्य वैभवम् ऋषिश्रीमान् हयग्रीवो विद्यामूर्तिस्व